चतुर्थस्कन्धे अथ एकविंशोऽध्यायः। व्यास उवाच अथ काले तु सम्प्राप्ते देवकी देवरूपिणी गर्भे दधारविधिवद् वसुदेवेन संगता। पूर्णेऽथ दशमे मासे सुषुवेषुतमुत्तमं रूपावयवसम्पन्नं देवकी प्रथमं तदा। तदा वसुदेवस्तां सत्यवाक्यानुमोदित भावित्वाच्च महाभागो देवकीं देवमातरं। वरोरुषमयं मे त्वं जानासि सुश्रुतान्पने मोचिता त्वं महाभागे शपथेन मया तदा। इमं पुत्रं सन्ते दास्यामि भ्रातृसूनवे खले कंसे विनाशार्थं दैवं किं वा करिष्यसि। विचित्रकर्मणां पाको दुर्जयो यकृतात्मभिः सर्वेषां किल जीवानां कालपाशानुवर्तिनां अत्र जीवस्य विधिनिर्मितं। देवक्युवाच स्वामिनः पूर्वं कृतं कर्म भोक्तव्यं सर्वथा नृभिः तीर्थैस्तपोभिर्दानवैः किं न याति क्षयं हि तत्। लिखितो धर्मशास्त्रेषु प्रायश्चित्तविधिर्नृप पूर्वजीतीनां पापानां विनाशाय महात्मभिः। ब्रह्मा हरि च शूरापो गुरुतल्पग द्वादशब्दव्रते चिर्णा शुद्धिमयाति यतस्ततः। मन्त्रवादिभिर्यथोदिष्टं प्रायश्चित्तं विधानतः तथा कृत्वा नरः पापान् मुच्यते वा न वा नघ। विहितवचनास्ते किं मुनयस्तत्त्वदर्शिनः याज्ञवल्क्यादय सर्वे धर्मशास्त्रप्रवर्तका भवितव्यं भवत्येव देवमनिश्चय प्रभो। आयुर्वेदसमित्यैव मन्त्रवादस्तथाखिल उद्यमस्तु वृथा सर्वमेवं च देवनिर्मितं भावितव्यं भवत्येव। प्रवृत्तिस्तु निरार्थिका अग्निष्टोमादिकं व्यर्थं नियतं स्वर्गसाधनं। यदा तदा प्रमाणं तु धर्मोक्षेदः कुतो न हि उद्यमे च कृते विधि प्रत्यक्षेनैव साध्यते। तस्मादत्र प्रायश्चित्कल्पितः यथायं बालकः क्षेमं प्राप्नोति मम पुत्रका मिथ्या यदि प्रकर्तव्यं वचनं शुभमीक्षता न तत्र दूषणं किञ्चित् प्रवदन्ति मनीषिणः। वासुदेव उवाच समाय महामाघे सत्यमेतद्ब्रवीमि ते उद्यम खलु कर्तव्य फलं देववशानुगं। त्रिविधानि ह कर्माणि संसारेऽत्र पुराविद प्रवदन्ति जीवानां पुराणेष्वागणेषु च। सञ्चितानि च जीर्णानि प्रारब्धानि सुमध्यमे वर्तमानानि वा मोरु त्रिविधानि हदेहिनां। शुभाशुभानि कर्माणि बीजभूतानि यानि च बहुजन्मसमुत्थानि काले तिष्ठन्ति सर्वथा। पूर्वदेहं परित्यज्य जीवः कर्मवशानुगः स्वर्गं वा नरकं वापि प्राप्नोति स्वकृतेन वै। दिव्यं देहश्च सम्प्राप्य यातना देहमर्थजम् भुनक्ति विधितान् भोगान्
स्वर्गे वा नरके तवा भोगान्ते च यदोत्पत्ते समयस्तस्य जायते लिङ्गदेहेन सहितं जायते जीवसंहितं तदेव संजितेभ्यश्च कर्मभिः पुनः योजयते वतनकालं कानि प्रकृतानि च देहेनानेन भाव्यानि शुभानि च शुभानि च प्रारब्धानि च जीवेन वर्तमानेन भाविनी संचितानि तथैवासु यथार्थं विहितेन च प्रारब्ध कर्मणां भोगः संशयो नान्यथा भवेत् तेनायमद्कुमारो वै देयः कंसाय सर्वथा न मिथ्या वचनं मेऽस्ति लोकनिन्दा विभूषितम् अग्निस्थिस्मितसंसारे धर्मसारे महात्मना दैवाधीनं हि सर्वेषां मरणं जननं तथा तस्माक्षोको न कर्तव्यो देहिनां हि निरर्थक सत्यं यस्य गतं कान्ते वृथा तस्यैव जीवितम् देवी सुतं शुभ्रं कंसाय प्रददाम्यहं सत्यसन्तरणा देवी शुभमग्रे भविष्यति कर्तव्यं सुकृतं पुंभिः सुखे दुःखे सति प्रिये सत्यसंरक्षणा देवी शुभमेव भविष्यति व्यास उवाच इत्युक्तवती कान्तेशा देवकी शोकसंयुता ददौ पुत्रं प्रसूतं च वेपमाना मनस्विनी वासुदेवेऽपि धर्मात्मा आदाय स्वसितं शिशुं जगाम कंससदनं मार्गे लोकैरभिश्रुता लोका ऊचु पश्यन्ति वासुदेवं भो लोका एव मनस्विनः स्ववाक्यमनुरुद्धैव बालमादाय यत्यसो मृत्यवेदातु कामोद्य सत्यवागनसूयक सफलं जीवितं चास्य धर्म पश्यन्तु चद्भुतं यः पुत्रं याति कंसाय दातुं कालात्मनोऽपि व्यास उवाच स्तूयमानस्तु प्राप्य कंसालयं नृप ददावस्मै कुमारं च जातमात्रममानुषं कंसोऽपि विस्मयं प्राप्तो दृष्ट्वा धैर्यमात्मभिः गृहीत्वा बालकं प्राह स्मितपूर्वमिदं वच धन्यस्त्वं सुरपुत्राय ज्ञाता पुत्रसमर्पणं मम मृत्युर्न चायं वै गिरा प्रोक्तश्चाष्टदं न हन्तव्यो कामं बालोऽयं यातु ते गृहम् अष्टमस्तु प्रदा कामं बालोऽयं यातु ते गृहम् अष्टमस्तु प्रदातव्यस्त्वया पुत्रो महामते इत्युक्त्वा वासुदेवाय ददावासुकलशिशुं गच्छत्वायमगृहे बाल क्षेमं तव नृप तमादाय तदा शरीर्जगाम स्वगृहं मुदा कंसोऽपि सचिवानाः वृथा किं घातये शिशुम् अष्टमा देवकी पुत्रान् मम मृत्युरुदायतम् अत किं प्रथमं बालम् हत्वा पापं करोम्यहं साधु साध्वीत्यप्युक्ता संस्थिता मन्त्रिषत्तमा विसर्जितास्तु कंसेन जगमुस्ते स्वगृहं प्रति गतेषु तेषु सम्प्राप्तो नारदो मुनिषत्तमा अभ्युनानर्घ्यपाद्यापि चकारो कुलसुतस्तथा पप्रच्छ कुशलं राजा तत्र गमनकारणं नारदस्तं तदोवाच स्मितपूर्वमिदं वच कंस महाभागा गतोऽहमहे पर्वतं तत्र ब्रह्मादयो देवा मन्त्रमचक्रुषमाहिता देवक्या वसुदेवस्य भार्यायां सुरसत्तमा तदर्थं तव विष्णुश्च जन्मचात्र करिष्यति तत् कथं नारित पुत्र त्वया नीतिं जानता कंस उवाच अष्टमं च निश्चयं
मृत्युर्मे देव भाषितं नारद उवाच न जानासि नृपश्रेष्ठ राजनीतिर्शुभाशुभा मायाबलं च देवानां ज्ञातं वदामि किं व्रीपुल्लोऽपि सुरेन् नोपेक्षा शुभमीक्षता स्मरेण क्रियायां तु सर्वे श्रमस्मृता मूर्खस्त्वमरिसत्त्वाङ्गः कृतोऽयं जनता त्वया इत्युक्त्वा श्रीगतः श्रीमान् नारदो देवदर्शन गतेऽथ नारदे कंस समाहूय बालकं पाषाणे प्रशयामास सुखं प्राप्य च सन्दधि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रायां संहितायां कंसेन देवकी प्रथमपुत्र वधवर्णनं नाम एकविंशोऽध्यायः। हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्।